ॐ अथ श्रीधूमावते अष्टोत्तरशतनामावलिः। श्रीधूमावत्यै नमः। श्रीधूम्रवर्णायै नमः। श्रीधूम्रपानपरायणायै नमः। श्रीधूम्राक्षमदिनै नमः। श्रीधन्यायै नमः। श्रीधन्यस्थाननिवासिनै नमः। श्री अघोराचारसन्तुष्टायै नमः। श्री अघोराचारमण्डितायै नमः। श्री अघोरमन्त्रसम्प्रीतायै नमः। श्री अघोरमन्त्रसम्पूजितायै नमः। श्री अट्टाटहासनिरतायै नमः। श्री मलिनाम्बरधारिणै नमः। श्री वृद्धायै नमः। श्री विरूपायै नमः। श्री विधवायै नमः। श्री विद्यायै नमः। श्री विरलाद्विजायै नमः। श्री प्रवृद्धगोणायै नमः। श्री कुमुख्यै नमः। श्री कुटिलायै नमः। श्री कुटिलेक्षणायै नमः। श्री कल्यायै नमः। श्री करालाशायै नमः। श्री कंकालै नमः। श्री शूर्पधारिणै नमः। श्री काकध्वजरथारूढायै नमः। श्री केवलायै नमः। श्री कठिनायै नमः। श्री कुहवे नमः। श्री क्षुतपिपासार्दितायै नमः। श्री नित्यायै नमः। श्री लल्लजिह्वायै नमः। श्री दिगंबरायै नमः। श्री दीर्घोदर्यै नमः। श्री दीर्घरवायै नमः। श्री दीर्घांग्यै नमः। श्री दीर्घमस्तकायै नमः। श्री विमुक्तकुन्तलायै नमः। श्री कीर्त्यायै नमः। श्री कैलासस्थानवासिनै नमः। श्री क्रूरायै नमः। श्री कालस्वरूपायै नमः। श्री कालचक्रप्रवृत्तिनै नमः। श्री विवरणायै नमः। श्री चञ्चलायै नमः। श्री दुष्टायै नमः। श्री दुष्टविध्वंसकारिणै नमः। श्री चण्डै नमः। श्री चण्डस्वरूपायै नमः। श्री चामुण्डायै नमः। श्री चण्डनीश्वरायै नमः। श्री चण्डवेगायै नमः। श्री चण्डगत्यै नमः। श्री चण्डविनाशिनै नमः। श्री मुण्डविनाशिनै नमः। श्री चाण्डालिनै नमः। श्री चित्ररेखायै नमः। श्री चित्राङ्ग्यै नमः। श्री चित्ररूपिणै नमः। श्री कृष्णायै नमः। श्री कपर्दिनै नमः। श्री कुल्लायै नमः। श्री कृष्णरूपायै नमः। श्री क्रियावत्यै नमः। श्री कुम्भस्तनै नमः। श्री महोर्मत्तायै नमः। श्री मदिरापानविह्वलायै नमः। श्री चतुर्भुजायै नमः। श्री लल्लजिह्वायै नमः। श्री शत्रुसंहारकारिणै नमः। श्री शवारूढायै नमः। श्री शवगतायै नमः। श्री शमशानस्थानवासिनै नमः। श्री दुराराध्यायै नमः। श्री दुराचारायै नमः। श्री दुर्जनप्रीतिदायिनै नमः। श्री निर्मांसायै नमः। श्री निराकारायै नमः। श्री धूमहस्तायै नमः। श्री वरान्वितायै नमः। श्री कलहायै नमः। श्री कलिप्रीतायै नमः। श्री कलिकलमशनाशिनै नमः। श्री महाकालस्वरूपायै नमः। श्री महाकालप्रपूजितायै नमः। श्री महादेवप्रियायै नमः। श्री मेधायै नमः। श्री महासंकष्टनाशिनै नमः। श्री भक्तप्रियायै नमः। श्री भक्तगत्यै नमः। श्री भक्तशत्रुविनाशिनै नमः। श्री भैरवै नमः। श्री भुवनायै नमः। श्री भीमायै नमः। श्री भारतै नमः। श्री भुवनात्मिकायै नमः। श्री भेरुण्डायै नमः। श्री भीमनयनायै नमः। श्री त्रिनेत्रायै नमः। श्री बहुरूपिणै नमः। श्री त्रिलोकेश्यै नमः। श्री त्रिकालज्ञायै नमः। श्री त्रिस्वरूपायै नमः। श्री त्रैतनवे नमः। श्री त्रिमूर्तै नमः। श्री तनवै नमः। श्री त्रिशक्तै नमः। श्री त्रिशूलिनै नमः। इति श्री धूमावतेष्टोत्तरशतनामावली सम्पूर्णम्।